शिवो महेश्वर शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च कट्वाङ्गी विष्णुवल्लभः सिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवा सर्वा स्त्रिलोकेशः सितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणि रज्जटाधरः कैलासवासी कवची कठोरा त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रिया अस्वरमया स्त्रयीमूर्ति रणीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हवि यज्ञमया अस्सोमः पञ्चवक्त्रा सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो गिरिशोगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुराराति प्रभगवान् प्रमथाधिपः मृत्युञ्जय सौक्ष्मतनु रज्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनजनकः चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्ति रनेकात्मा सात्विक शुद्धविग्रहः शाश्वतः खण्डपरशु प्रजः पाशविमोचकः मृडः पशुपति प्रदेवो महादेवोऽव्ययो हरिः पूषदन्तभि दव्यघ्रो दक्षाध्वरहरो हरः भगनेत्रभि दव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्ता स्तारकः परमेश्वरः एवं श्री शम्भुदेवस्य नाम्नामष्टोत्तरं शतम् इति श्री शिवाष्टोत्तरशतनामस्तोत्ररत्नं समाप्तम्।